ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಶ್ರೀ ಗುರುರಾಯರ ಪರಮ ಶಿಷ್ಯರು ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಸ್ತೋತ್ರವನ್ನು ಬರೆದಿದ್ದಾರೆ ಆ ಸ್ತೋತ್ರದಿಂದ ಎರಡು ಸಾಲನ್ನು ಇಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿದರೆ ಸರ್ವ ಅಭೀಷ್ಟ ಫಲಗಳು ಅಂದರೆ ಮನದ ಇಚ್ಛೆಗಳು ಈಡೇರುತ್ತವೆ ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಭೂತ ಪ್ರೇತ ಪೀಡೆ ದೂರವಾಗುತ್ತದೆ ಪ್ರತಿ ಗುರುವಾರ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ ತುಂಬಾ ಶೀಘ್ರದಲ್ಲಿ ಫಲ ಸಿಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಉತ್ಕ್ರಾಮಂತಂ ಸ್ಥಿತಂ ವಾಪಿ ಭುಂಜಾನಂ ವಾ ಗುಣಾನ್ವಿತಂ ವಿಮೂಢಾನಾನು ಪಶ್ಯಂತಿ ಪಶ್ಯಂತಿ ಜ್ಞಾನ ಚಕ್ಷುಷಃ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಶರೀರದಿಂದ ಹೊರಟು ಹೋಗುವಂತಹ ಶರೀರದಲ್ಲಿ ಇರುವಂಥ ಗುಣಗಳಿಂದ ಕೂಡಿ ಉಪಭೋಗಗಳನ್ನು ಹೊಂದುವಂಥ ಈ ಜೀವವನ್ನು ಮೂಡರು ತಿಳಿದಿರುವುದಿಲ್ಲ ಜ್ಞಾನಿಗಳು ಜ್ಞಾನಚಕ್ಷುವಿನಿಂದ ತಿಳಿದಿರುವರು ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ಗುರುಗಳೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಸರ್ವಾಭೀಷಾರ್ಥ ಸಿದ್ಧ ನಮಸ್ಕಾರ तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थि ज्ञान सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये वेद सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थि ज्ञान सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये ज्ञान सिद्धये सर्वाभीषार्थ नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थ नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थ नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीशार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीषार्थ सिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञान सिद्धये नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थिज्ञानसिद्धये